धारावाहिकं गीताप्रश्नोत्तरं सप्तमोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अर्जुन उवाच। हे कृष्ण, त्वं यं योगिनं सर्वश्रेष्ठं मन्यसे, किम् अहमपि तादृशः भवितुम् अर्हिष्यामि वा? श्रीकृष्ण उवाच। आम्, अवश्यम् अर्हिष्यसि। तदर्थं कः उपायः प्रभो? अहो पार्थ, त्वं मयि एव संलग्नः भव। मदाश्रयं स्वीकुरु, मामेव भज, मत्परायणः भव। मम पूर्णस्वरूपं ज्ञातुं चेत् तदर्थं प्रयत्नं कुरु। शृणु, तत् मे समग्ररूपं बोधयितुम् अहं त्वां प्रति विज्ञानसहितं ज्ञानं सम्पूर्णतया प्रवक्ष्ये। यत् ज्ञात्वा तव अस्मिन् मनुष्यलोके अन्यत् न किमपि ज्ञातुम् अवशिष्यते। यदि एवं स्यात् तर्हि सर्वे मनुष्याः भवन्तं कथं वा न जानन्ति? मद्विषये मनुष्याणां स्वतः प्रवृत्तिः स्वाभाविकतया न भवति। सहस्रेषु कश्चन एकः एव स्वनिःश्रेयसाय प्रयतते। तेषु प्रयतमानेषु सिद्धेषु अपि कश्चिद् एकः एव मम समग्ररूपम् अभिजानाति। भगवन्, तव तत् समग्ररूपम् इत्युक्ते किम्? अर्जुन, शृणु तावत्। भूमिः, जलम्, अग्निः, वायुः, आकाशः, मनः, बुद्धिः, अहङ्कारः चेति एषा अष्टविधा मदीया अपरा जडा वा प्रकृतिः विद्यते। एनां विहाय अन्या सर्वा मम जीवरूपा परा उत्कृष्टा वा प्रकृतिः अस्ति। यया प्रकृत्या अहं ममत्वेन जगदिदं धार्यते। अतः अपरा परा चेति द्वयोः प्रकृत्योः संयोगात् हि समस्तप्राणिनः जायन्ते। अन्यदपि मूलकारणं स्यात् किम् भगवन्? आम्, तव उत्तमा जिज्ञासा अस्तीयम् अर्जुन। सर्वस्य जगतः मूलकारणं तु अहमेव अस्मि, नान्यः कोऽपि। यतो हि एतद् अखिलं जगत् मत्तः एव समुत्पद्यते, पुनः मयि एव विलीनं भवति। अतः अस्य जगतः उत्पत्तिलयादीनां कारणं तु केवलः अहमेव, न अपरः कश्चन किञ्चिदपि कारणं स्यात् अत्र। उदाहरणत्वेन, यदि कार्पासेन निर्मिताः मणयः कार्पाससूत्रेण हि कृत्यते, तर्हि सा माला कार्पासमयी भवति नु। तद्वत् अस्मिन् जगति अहं जगन्मयः वर्ते। अतः त्वं मां सर्वात्मा इत्येवं जानीहि अर्जुन। भगवन्, एतत्तु सत्यमेव यत् कार्पासेन निर्मितवस्तु कार्पासमयं हि भवति इति। परन्तु भवान् जगन्मयः अस्ति इति चेत् अहं कथं जानीयाम्? हे पार्थ, अहं हि सर्वम् अस्मि इति त्वं जानीहि। पश्य, वारिषु अहं रसः अस्मि, सूर्ये चन्द्रमसि चाहं प्रकाशः अस्मि, सर्वेषु वेदेषु अहं प्रणवः अर्थात् ओङ्कारः अस्मि, आकाशे च शब्दः अस्मि, मनुष्येषु स्थितं पौरुषम् अहमेव अस्मि, भूमौ स्थितः पुण्यगन्धः अहमेव अस्मि, एवमेव पावके तेजः, सर्वेषु भूतेषु जीवनशक्तिः च अस्म्यहम्। तपस्विषु तपश्चर्या, सर्वभूतानां सनातनं बीजं च मामेव विद्धि। एवञ्च बुद्धिमतां बुद्धिः, तेजस्विनां तेजः च अहमेव स्याम्। बलवतां कामरागादिभिः रहितं बलं, तथैव मनुष्येषु धर्मयुक्तः कामः अपि अहमेव वर्ते। अर्जुन, किमधिकम्? ये सात्विकाः, राजसाः, तामसाः च यावन्तः भावाः सन्ति, ते सर्वे मद्द्वारा हि जायन्ते इति त्वं जानीहि। तथापि
अहं तेषु ते च मयि न सन्ति। अर्थात् तेभ्यः अहं सर्वथा अतीतः निर्लिप्तः वा वर्ते। भगवन्, यदि भवान् तादृशः एव वर्तते तर्हि मनुष्याः सर्वे भवन्तम् एव कस्मात् हेतोः न अवगच्छेयुः? एते सर्वे मनुष्याः स्वाभाविकतया हि सत्त्वं रजः तमः चेति त्रिभिर्गुणैः मोहिताः भवन्ति। अर्थात् सांसारिकविषयेषु एव आसक्ताः आशाबद्धाः च तिष्ठन्ति। तेनैव कारणेन ते परमव्ययम् अविनाशिनं वा मां न अवगच्छन्ति। तत् पुनः के भवन्तम् अवगच्छन्ति? अर्जुन, एतैः त्रिभिर्गुणैः युक्ता मदीया माया तरितुं प्रायः न शक्यते। इयम् अत्यन्तं दुष्करा अस्ति। परन्तु ये अस्याः मायायाः पराङ्मुखाः सन्तः केवलं मामेव प्रपद्यन्ते ते मत्कृपया मायाम् एतां तरन्ति। अथवा मम सुष्ठुज्ञातरः भवन्ति ते। भगवन्, त्वत्प्रसादात् यदि मनुष्याः मायां तरन्ति तर्हि पुनः कस्मात् निमित्तात् सर्वे तव शरणं न आगच्छेयुः? अर्जुन, ये आसुरस्वभावम् आश्रिताः सन्ति ते मायया पिहितज्ञानाः हि स्युः इति अवगच्छ। एतादृशाः दुष्कृतिनः नराधमाः अन्यदेवप्रियाः मूढाः च मम शरणं नायान्ति। तर्हि भवन्तं प्रपन्नाः के सन्ति? हे भरतश्रेष्ठ, मां प्रपन्नाश्चतुर्विधाः सुकृतिनः भक्ताः सन्ति लोके। यथा अर्थार्थी, आर्तः, जिज्ञासु, ज्ञानी च इत्येते। मां भजन्ति अर्थात् मां प्रपन्नाः सन्ति। भगवन्, चतुर्णाम् एतेषां श्रेष्ठः कः? एतेषु चतुर्विधेष्वपि भक्तेषु तु अनन्यभक्तिमान् प्रेमयुक्तः ज्ञानी हि श्रेष्ठः। यतो हि सः प्रेमी निरन्तरं मयि एव संलग्नः तिष्ठति। अत एव अहं तस्य अतिप्रियः अस्मि, स च मम अतिप्रियः वर्तते। अन्ये भक्ताः श्रेष्ठाः न सन्ति किम्? मद्दृष्ट्या ते सर्वे अपि श्रेष्ठाः, उदाराश्च सन्ति अर्जुन। प्रेमिभक्तस्य वैशिष्ट्यं किं भगवन्? प्रेमिभक्तः तु ममैव आत्मा वर्तते इति मे मतम्। यतो हि सः मामेव अनुत्तमां गतिं मत्वा सततं सर्वथा च मय्येव अवस्थितः भवति। तात्पर्यं यत् अन्यविधानां भक्तानां मनसि अर्थलाभः, तत्त्वज्ञानप्राप्तिः, सङ्कटादीनां दूरीकरणम् इत्यादि विविधा इच्छा भवति। परन्तु ज्ञानिभक्तस्य मनसि न काचिदपि इच्छा अवशिष्यते। भगवन्, ज्ञानिभक्तस्य एतावान् महिमा कथं जातः? अर्जुन, बहूनां जन्मनाम् अन्ते मनुष्यजन्मनि अस्मिन् मदीयं शरणं प्रति आगत्य वासुदेवः सर्वम् इति स्पष्टं ज्ञातवान् महात्मा संसारेऽस्मिन् अत्यन्तं दुर्लभः उच्यते। अतः पार्थ, त्वमपि एतादृशः महात्मा भव। प्रेमिभक्तसदृशाः अन्ये भक्ताः न सन्ति इत्यत्र किं कारणं भगवन्? अन्यविधाः भक्ताः प्रायशः विविधकामनाभिः युक्ताः भवन्ति। तेषु वासुदेवः सर्वम् इति भावना न दृश्यते। एतादृशाः स्वभावपरवशाः मनुष्याः मम शरणागतिम् अस्वीकृत्य स्वकामनापूर्तये अनेकान् उपायान् नियमान् च धारयन्ति। अन्यदेवान् प्रपद्यन्ते,
अनुपासते च। तर्हि भवान् तान् स्वदिशि कथं वा न कर्षयति प्रभो? तथा न शक्यते अर्जुन। मया तेभ्यः स्वातन्त्र्यं दत्तमस्ति, अतः तस्य अपहरणम् अनुचितम्। प्रत्युत यः मनुष्यः यन्देवं पूजयितुम् इच्छति तं प्रति अहं तस्य श्रद्धां दृढीकरोमि। सः तया श्रद्धया युक्तः सकामभावेन तं देवं पूजयति। परन्तु विशेषवार्ता यत् तया उपासनया सः यत् फलं प्राप्नोति तत्तु मया एव विहितं फलं स्यादिति। किन्तु सकामभावेन देवोपासनां कर्तारः ते अल्पबुद्धयः भवन्ति। एवम् अन्तवत् उत्पत्तिविनाशशीलं फलं च प्राप्नुवन्ति, न वा ते मां प्राप्नुयुः। एतादृशाः अन्यदेवपूजकाः भक्ताः अधिकात् अधिकं देवानां पुनरावर्तिनः लोकान् प्राप्तुम् अर्हेयुः। परं मे भक्ताः तु मामेव प्राप्नुवन्ति। यदि ते त्वामेव प्राप्नुयुः तर्हि सर्वे मनुष्याः तव भक्ताः किमर्थं न भवन्ति भगवन्? पार्थ, बुद्धिरहिताः मनुष्याः मम अनाशिनं परं भावम् अजानन्तः अव्यक्तं परमात्मानं मां जन्ममरणधर्माणं सामान्यं मनुष्यं मन्यन्ते। अतः ते कथं वा मम भक्ताः भवेयुः? युद्धक्षेत्रे श्रीकृष्णार्जुनयोर्मध्ये यः योगसम्बद्धः संवादः प्रवर्तमानः वर्तते तदेव कथनं राजभवने स्थितः सञ्जयः यथावत् धृतराष्ट्रं श्रावयन् अस्ति। अयं क्रमः धारावाहिकतया उभयथा प्रवर्तमानः वर्तते। अस्मिन् सप्तमाध्याये भगवान् ज्ञानविज्ञानमाध्यमेन स्वकीया सर्वव्यापकता, सूत्रमणिवत् सर्वत्र स्वस्वरूपस्य व्याप्तिः इत्यादि विषयेषु अर्जुनं प्रबोधयन् अस्ति। अस्य अध्यायस्य अन्तिमभागस्य प्रश्नोत्तरम् एवमस्ति। ते ज्ञानरहिताः तव परमं भावं न जानन्ति इति तु स्वाभाविकम् एव। न जानन्तु नाम ते, परन्तु भवान् तेषां पुरतः वास्तविकरूपेण न प्रकटीभवति इत्यत्र किं कारणं स्यात् भगवन्? अर्जुन, यदा ते पिहितज्ञानाः विमूढाः माम् अजन्मानम् अविनाशिनं च न मन्यन्ते तदा स्वयोगमायया समावृतोऽहं तेषां सम्मुखे कथं वा प्रकटीभवेयम्? तत्तु न शक्यते मया कथमपि। भवन्तं तद् योगमायायाः आवरणं न आवृणुयात् किम्? न हि अर्जुन, अहं तु अतीतानि वर्तमानानि भविष्याणि च सर्वाणि भूतानि सम्यक् जानामि। परन्तु मायामोहितेषु तेषु जीवेषु न कश्चनापि माम् अभिजानाति। ते भवन्तं न जानन्ति इत्यत्र किं मुख्यकारणम्? हे भारत, तेषां मे अनवबोधनविषये मुख्यकारणं तु रागद्वेषजनितः द्वन्द्वमोहः एव। एतेन द्वन्द्वमोहेन एव सर्वे प्राणिनः जन्ममरणरूपां संसृतिम् अधिगच्छन्ति। तर्हि किं भगवन्, सर्वे प्राणिनः मनुष्याः वा द्वन्द्वमोहेन सदा समावृताः एव सन्ति? सर्वे न अर्जुन, येषां पुण्यकर्तॄणां मनुष्याणां पापानि नष्टानि स्युः ते द्वन्द्वमोहादिभ्यः विमुक्ताः भवन्ति। ते च दृढव्रताः सन्तः मामेव भजन्ति। ते दृढव्रताः सन्तः त्वां भजन्ति इत्यनेन कार्येण तेषां किं भवेत्?
अर्जुन, ये जन्ममरणादिदुःखेभ्यः मुक्तिं लब्धुम् इच्छन्ति ते केवलं मामेव समाश्रित्य तदर्थं प्रयतन्ते। ते तद्ब्रह्म अखिलम् अध्यात्मम् अखिलं कर्म च जानन्ति। एवमेव ते अधिभूतम् अधिदैवम् अधियज्ञं चेत्यनेन सहैव माम् अर्थात् वासुदेवः सर्वम् इति समग्ररूपं जानन्ति। अन्यच्च अन्तकाले ते अनन्यभक्ताः मामेव प्राप्नुवन्ति। इति श्रीमद्भगवद्गीता मूलग्रन्थम् अनुसृत्य सज्जीकृतस्य अस्य प्रश्नोत्तरक्रमस्य ज्ञानविज्ञानयोगनामकः 7मोऽध्यायः सम्पूर्णः। श्रीकृष्णार्पणमस्तु।